अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य आकाशवाण्याः मन की बात इत्येतस्य मासिक कार्यक्रमस्य माध्यमेन देशविदेशवासिभिः सह स्वीय विचारान् संविभाजयेत्। प्रातः 11 वादने प्रसार्यमाणस्य मन की बात इत्येतस्य कार्यक्रमस्य 27-तमं संस्करणमस्ति एतत्। मलेशिया देशे 47तमस्य आसियान शिखर सम्मेलनस्य अद्य प्रभृति प्रारम्भः। प्रधानमन्त्री नरेन्द्र मोदी दृश्य श्रव्य प्रणालिकया भवेत् सम्मेलने समुपस्थितः। उपराष्ट्रपतेः सीपी राधाकृष्णन् वर्यस्य अद्य प्रभृति द्विदिनात्मिकी सेशेल्स देशयात्रा। नवनिर्वाचितस्य राष्ट्रपतेः डॉक्टर पैट्रिक हर्मिनी इत्येतस्य शपथ ग्रहण समारोहे भवेत् असौ उपस्थितः। बिहार राज्ये सकलानि अपि दलानि निर्वाचन प्रचारे सन्ति संलग्नानि। भाजपा नेता अमित शाहः, नीतीश कुमारः, तेजस्वी यादवः, चिराग पासवानः अथ अन्ये अपि वरिष्ठाः नेतारः निर्वाचन प्रचारं सजवं समाचर्य जनमतं प्राप्तुं प्रयतन्ते। तावत् भागपा माले इत्येतत् पक्षतः अद्य प्रकाशितं स्यात् घोषणापत्रम्। क्रीडावार्तायाम् आईसीसी महिला विश्वकप इति प्रतियोगितायां भारतस्य बांग्लादेशेन समम् अन्तिमा स्पर्धा अद्य। भारतेन प्राक् एव प्रतियोगितायाः उपान्त्यचक्रे स्थानमस्ति सुनिश्चितम्। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11 वादने आकाशवाण्यां मन की बात इत्याख्ये कार्यक्रमे देशविदेशवासिभिः समं स्वीयान् विचारान् संविभाजयेत्। इदं हि मन की बात इत्येतस्य कार्यक्रमस्य 27-तमं संस्करणं भवेत्। एषः मन की बात इति कार्यक्रमः आकाशवाणी दूरदर्शनयोः सकलाभ्यः वाहिनीभ्यः प्रसारितः भवेत्। तत्रैव एतस्य कार्यक्रमस्य प्रत्यक्ष प्रसारणं डीडी न्यूज़, आकाशवाणी, प्रधानमन्त्री कार्यालय, सूचना प्रसारण मन्त्रालयानां यूट्यूब वाहिन्याम् अपि भवेत्। तदनु प्रसारभारती कार्यक्रमस्य एतस्य हिंदी संस्करणं प्रसारणानन्तरं क्षेत्रीयभाषासु अपि एतं कार्यक्रमं प्रसारयेत्। मलेशिया देशस्य कुआलालम्पुरे अद्य प्रभृति समावेशितायाः अथ स्थिरतायाः विषये 47तमस्य आसियान शिखर सम्मेलनस्य आयोजनं भवति। तावत् एतस्य शिखर सम्मेलनस्य उद्घाटनसत्रे सर्वे एव आसियान सम्बद्धाः नेतारः सम्मिलिताः भविष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी आभासीय पटलमाध्यमेन एतस्मिन् सम्मेलने सम्मिलितः भवेत्। सम्मेलनावधौ तिमोर लेस्ते इत्येतस्य देशस्य आसियान समूहे प्रवेशसम्बद्धे घोषणापत्रे हस्ताक्षरमपि भवेत्। आसियान शिखर सम्मेलनम् अतिरिच्य नैकानि सम्मेलनानि अपि तत्र निर्धारितानि सन्ति। तावत् निर्धारितेषु शिखर सम्मेलनेषु आसियान शिखर सम्मेलनम् अथ ऑस्ट्रेलिया, चीन, भारत, जापान, कोरिया गणराज्य, रशिया, संयुक्त राज्य अमेरिका देशानां ASEAN+1 इत्येतानि शिखर सम्मेलनानि समाविष्टानि सन्ति। सेशेल्स प्रशासनस्य आमन्त्रणं स्वीकृत्य उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः अद्य सेशेल्स देशं गतः अस्ति। द्विदिनात्मिके स्वीय यात्रावधौ उपराष्ट्रपतिः तत्र सेशेल्स देशस्य नवनिर्वाचितस्य राष्ट्रपतेः डॉक्टर पैट्रिक हर्मिनी इत्येतस्य शपथग्रहण समारोहे भारत प्रशासनपक्षतः प्रतिनिधित्वं कुर्यात्। सममेव उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः डॉक्टर हर्मिनी इत्येतस्मै नवपदभारग्रहणाय भारतपक्षतः शुभकामनाः प्रदद्यात्। भारत सेशेल्स देशयोः मध्यगताः गहन दीर्घकालिक विश्वासपूर्ण सम्बन्धान् अपि सविशेषं प्रकाशयिष्यति। अवधेयं यत् सेशेल्स देशः भारतस्य महासागरनीतिं ग्लोबल साउथ इत्येतं च प्रति भारतस्य प्रतिबद्धतायाः एकः महत्वपूर्णः सहभागी देशः अस्ति। उपराष्ट्रपतेः अनया यात्रया उभयोः देशयोः सम्बन्धाः इतोपि सुदृढाः भविष्यन्ति। बिहार राज्ये सकलानि अपि दलानि निर्वाचन प्रचारे सन्ति संलग्नानि। एतस्मिन् क्रमे गतदिने भाजपा नेता अमित शाहः, नीतीश कुमारः, तेजस्वी यादवः,
चिराग पासवानः अथ अन्येषामपि विभिन्नानां राजनीतिकदलानां वरिष्ठाः नेतारः निर्वाचनप्रचारं सजवं समाचर्य जनमतं प्राप्तुं प्रयतन्ते। नेतारः अद्य अपि राज्ये निर्वाचनप्रचारं सजवं कुर्युः। तावत् भागपा माले इत्येतत् पक्षतः अद्य निर्वाचनपरं घोषणापत्रं प्रकाशितं स्यात्। तत्रैव जदयू दलेन विद्रोहिनेतॄणां विरोधे कार्यं कृत्वा 4 पूर्वविधायकान् समेत्य आहत्य 12 नेतारः स्वीयदलात् निष्कासिताः। तत्रैव केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः गतदिने बिहारराज्ये मुंगेर नगरस्य नौवागढ़ी स्थले विशालां जनसभां सम्बोधितवान्। अत्रान्तरे अमित शाहः एनडीए इत्येतस्याः राष्ट्रिय जनतान्त्रिक संयुतेः 4 प्रत्याशिनां समर्थने जनमतं प्राप्तुं जनान् निवेदितवान्। एते 4 प्रत्याशिनः सन्ति तारापुरस्य भाजपादलस्य सम्राट चौधरी, मुंगेर नगरस्य भाजपादलीयः कुमार प्रणयः, जमालपुरस्य जदयू इत्येतस्य दलस्य नचिकेता मण्डलः अथ सूर्यगढ़ा नगरस्य जदयू दलीयः प्रत्याशिः नामानन्द मण्डलः। तावत् अमित शाहस्य जनसभा सम्बोधनसमये मञ्चे एते 4 एव प्रत्याशिनः समुपस्थिताः आसन्। स्वीये सम्बोधने अमित शाहः अभिव्यक्तवान् यत् एतस्मिन् निर्वाचने एनडीए इत्येतस्य 5 दलानि 5 पाण्डवानां सदृशमेव मिलित्वा नैर्वाचनिकरणे स्पर्धन्ते। तत्रैव महासंयुतौ आसनानाम् आवण्टनक्रमे साम्प्रतमपि संघर्षः जायते। एक बार एनडीए के सारे दल, 5 दल, जदयू, भाजपा, हम पार्टी, पासवान जी की पार्टी, कुशवाहा जी की पार्टी, 5 पांडवों की तरह एकजुट होकर चुनाव लड़ रहे हैं। और दूसरी ओर महागठबंधन में टिकटों के मामले पर ही लठमारी हो गई। इनका ना नेता है, ना नियत है, ना नेतृत्व है। अपरत्र केन्द्रीय गृहमन्त्री अमित शाहः बिहारराज्यस्य खगड़िया स्थले अपि विशालां जनसभां सम्बोधितवान्। तत्र असौ छठीति पर्व आलक्ष्य जनेभ्यः शुभकामनाः प्रदत्तवान्। तावत् गृहमन्त्री तत्र कथितवान् यत् अयं संघर्षः विधायकमन्त्री मुख्यमन्त्रिपदेभ्यः नैव अस्ति। इदं तु निर्वाचनायोगेन सुनिश्चीयते यत् बिहारराज्ये कीदृशं प्रशासनं भवेत् इति। भाइयों बहनों, ये जो लड़ाई है, ये किसी को विधायक बनाने के लिए, मंत्री बनाने के लिए, मुख्यमंत्री बनाने के लिए चुनावी लड़ाई नहीं है। ये चुनाव जो है वो निर्णय करने वाला है, फैसला करने वाला है कि फिर से जंगल राज बिहार में लाना है या विकास का राज लाना है। आरजेडी नेतुः तेजस्वी यादवस्य समस्याः इतोपि समेधिताः। तेजस्वी यादवं विरुध्य आरोपः अस्ति यत् असौ निर्वाचनप्रचाराय स्वीये आधिकारिके सामाजिके सञ्जालपटले AI इति कृत्रिमबुद्धिमत्ता प्रयोगपुरस्सरं निर्मितानां निषिद्धानां भ्रामकदृश्यश्रव्यसामग्रीणां प्रयोगं करोति। एषा AI निर्मिता दृश्यश्रव्यसामग्री बिहारराज्यस्य मुख्यमन्त्रिणः नीतीशकुमारस्य अथ उपमुख्यमन्त्रिणः सम्राट चौधरी इत्येतस्य छविम् आलक्ष्य अस्वीकारात्मकं प्रभावम् उत्पादयति। एतस्य प्रकरणस्य विरोधे भाजपादलेन राज्यस्य निर्वाचनायोगे परिदेवना पञ्जीकारिता अस्ति। तेजस्वी यादवस्य विरोधे आचारसंहितायाः उल्लङ्घनस्य अपि आरोपः प्रकाशितः अस्ति। मन्त्रिमण्डल सचिवः डॉक्टर टीवी सोमनाथन इत्येषः बंगालखात्यां सम्भाव्यमानस्य चक्रवातस्य सज्जतायाः समीक्षार्थं निर्मितस्य राष्ट्रिय संकट प्रबन्धन समितेः उपवेशनस्य अध्यक्षतां कृतवान्। तावत् तमिलनाडु, आन्ध्रप्रदेश, पुदुच्चेरी राज्यानां मुख्यसचिवाः अथ ओडिशा राज्यस्य अतिरिक्त मुख्यसचिवः तस्यै समितये चक्रवातसम्बद्धविषये सूचनाः प्रदत्तवन्तः अथ सुरक्षार्थं समुत्थाप्यमानानाम् उपायानां विषये अपि सूचनाः प्रकाशितवन्तः। उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः गतदिने गौतमबुद्धनगरस्य जेवर स्थले निर्माणाधीनस्य नोएडा अन्ताराष्ट्रिय विमानपत्तनस्थलस्य वायवीयं स्थलीयं च सर्वेक्षणं कृतवान्।
सममेव मुख्यमंत्री विमानपत्तनस्य निर्माणमुद्दिश्य प्रचल्यमानानां विकासपराणां कार्याणां समीक्षणार्थम् अधिकारिभिः साकम् उपवेशनमपि विहितवान्। अद्य सूर्यषष्ठीपर्वणः द्वितीयं दिनमस्ति। तावत् अद्य खरना इत्येतेन व्रतानुष्ठानेन समं 36 होरात्मकः निर्जलव्रतः समारभते। अनुक्रमं तावत् ये व्रतिनः सन्ति ते सायंकाले भगवते सूर्याय अर्घ्यं समर्प्य प्रसादग्रहणं करिष्यन्ति। अवधातव्यमस्ति यत् व्रतधारिणः सूर्यस्य पूजायाः अनन्तरं 36 होरात्मकस्य जलरहितस्य व्रतस्य सङ्कल्पं स्वीकरिष्यन्ति। एतस्मिन् अवसरे व्रतधारिण्यः याः महिलाः सन्ति ताः च पूर्णनिष्ठया साकमेव सूर्यदेवस्य आराधनां कुर्वन्ति इत्यस्ति विशेषः। क्रीडावार्तायाम् ICC महिला विश्वकप इति प्रतियोगितायाम् अद्य भारतस्य बांग्लादेशेन समम् अन्तिमा स्पर्धा भवेत्। तावत् भारतेन एतस्यां प्रतियोगितायां प्रागेव उपान्त्यचक्रे स्थानं सुनिश्चितम् अस्ति। एतेन सहैव एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।